अस्मद्गुरुभ्यो नमः। लक्ष्मीनाथसमारम्भां नाथयामनमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्परं। वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। श्रीमते रामानुजायतिराजविंशति यः स्तुतिं इति प्रतिप्रसादं व्याजहार इति राजविंशतिं तं प्रपन्नजनचातुकां बुधं नौमि सौम्यवरदायकं श्रीमाधवाङ्घ्रिजलद्भयनित्यसेव प्रेमाविलासे पराङ्कुशपादभक्तं कामादिदोषपरमारदोषहरमां सदाश्रितानां रामानुजं यतिपतिं प्रणमामि मोहोग्न श्रीरङ्गराजचरणाम्बुजराजपं भुजराजहंसं श्रीमत्पराङ्कुशपदां भजराजं श्रीभट्टनाथपरकालमुखाब्जमित्रं श्रीवत्ससिंहशरणं यतिराजमेदे वाचायतीन्द्र अनसावपुषाच पादारविन्दगणं भजतां गुरूणां पुरादिनाथकुरुके समुखाब्जपुंसां पदारचिन्तनपरः सततं भवेयं नित्यं यतीन्द्रतो दिव्य अपः स्मृतो ये सक्तं मनोभूतवाग्गुणकीर्तने असौ कृच्छं च दास्यकर्णे तु करद्वयस्य मुच्यन्तरे अस्तु मुखं कर्णत्रयम् अष्टाक्षराख्यमनुराजप्रदात्रयार्थ निष्ठां ममात्र वितराज्य यतीन्द्रनाथः शिष्टाग्रगण्यजनसैन्य भवत्पदाब्जे पृष्ठोऽस्तु नित्यानुभूय ममास्य बोधिः अल्पापमेन भवदीयपदाब्जभक्तिः शब्दादिभोगरुचिरस्महमेदते मत्पावमेहि विधानमुष्य नान्यात् प्रहार्याद्यतराजदैकसिन्धोः उच्चापसन्नरवकुशोस्तमहे मे दृशोऽपि सच्चासिद्धिनिखिलात्मगुणाश्रयोऽयम् इच्छाधरेण कृतनोऽपि मेधः प्रवक्तं अध्यापि वञ्चन परोऽत्र यतीन्द्रनावर्ते दुःखावहो अमिनिशं तव दुष्टचेष्टः शब्दादिभोगनिरतः शरणागताख्यः तत्पारभक्ति इव शिष्टजनोपमध्ये नित्याचरामेतराज ततोऽस्ममोक्तः नित्यं त्वहं परिभवामि गुरुं च मन्त्रं तद्देवतामपि न किञ्चिदोहो बिभेवि युद्धं सटोऽप्यसटवद्भवदीयसङ्के पुष्टशरामेतराज ततोऽस्ममोक्तः हा हन्त हन्त मनसा क्रिया च वाचा योऽहं चरामि सततं त्रिविधापचारान् सोऽहं तव प्रियकरः प्रियकृद्यद्वेव कालं मया मेतराज ततोऽस्मि मूर्खः पापे कृते यदि भवन्तु भयानुतापलज्जा पुनः करणमस्य कथं घटेत मोहेन मे न भवतीव भयादुलेशः तस्मात् पुनरघं यतिराज कुर्वे अन्तर्बहिः सकलवस्तुषु स्नन्तमेषम् आन्धः पुरःस्थितमिवामयीक्षमाणः कन्दर्पहस्य हृदयः सततं भवामि हन्त त्वदग्रमणं यतीन्द्रनार्हः तापत्रयजनदुःखः निपातिनोऽपि देहस्थितो मम रुचिरस्तु न तन्निवृत्तौ एतस्कारणमहो मम पापमेव नाथ तमेव तज्जतिराजशीघ्रं वाचामगोचरामनगुणदेशकाग्रह कुरादिनादकदिता किल नैच्छपात्रम् एषोऽहमेव न पुनर्जगति दृशस्तत्
రామానుజాయ కరుణైవతు మద్గతస్తే హితిస్తే శుద్ధాత్మయామన గురోత్తమ కోరనాథ భట్ట వాక్యదేశకో దేశకవైరోక్త సమస్తనైత్యం ఆద్యస్య పంకచతమే మమ యోహలోకే తస్మాజ్జతీంద్రకరుణైతు మద్గతస్తే శబ్దాదిభోగవిషయారుచిరస్మధియా నష్టా భవద్భిః భవద్భయాయతీంద్ర తద్దాసగణనాచరమావైధో చరమావధో యః తద్దాసతై సతజిగరసాతా విరతా మమాస్తు సుతగ్రవేద్య నిజ దివ్యగుణస్వరూపः ప్రత్యక్షతాముపాగతిస్త్విహిరంగరాజः పశ్య పదా సదా భవతే తరాజి తస్మాత్ శక్తి స్వకీయజనపాప విమోచనే త్వం కాలత్రయోపి కర్ణత్రయ నిర్మితాతి పాపక్రియాసరణం భగవత ఘ్నీమైన సా చ త్వయి కమలా రమణా అర్థితాయ క్షేమః స ఏవ హేతీంద్ర భవశ్రితానం శ్రీమాన్ యతీంద్ర తవ దివ్యపదాబ్జహేవం శ్రీశైలనాథకరుణాపరిణామదత్తాం తామన్మహం మం అవివర్ధయ నాదస్తస్యాః కామం విరుద్ధమఖిలం చ నివర్తయ త్వం విజ్ఞాపనం యదిదమజ్జతు మామకీరాం అంగీకురుస్వేతరాజదయాంభురాసే ఆజ్ఞోయమాత్మగుణవేశైవంజితస్య తస్మాద్ధనంగ శరణో భవतीति మత్వా इति यतिकुलधुर्यमेधमानैः श्रुतिमधुरैरुदितैः प्रदर्शयन्तं वरवरमुनिमेव चिन्तयन्ति मतुर्यमेति नित्यनिरतच्छयं प्रसादम् इति यतिराजविंशति स्वस्ति यतिराजविंशति स्वस्ति।